क्षणेनैव अस्माकम् अतिथयः सभागृहम् आगच्छन्ति। तावत् तान् प्रतिपालयामः। केन्द्रीय संस्कृत विश्वविद्यालयस्य मुख्यालये अद्य संस्कृत सप्ताह समारोहस्य उद्घाटनं क्रियते कविसपर्यया। आदौ अहम् अस्माकम् आमन्त्रितान् अतिथीन् निवेदयामि ते कृपया मंगलप्रदीप प्रदीपनेन सत्रस्य कविसपर्यायाः अस्याः शुभारम्भं कुर्वन्तु इति। एवमेव आभासपटले अस्माभिः सह संयुक्ताः सन्ति प्रोफेसर रामकुमार शर्मा महोदयाः। प्रोफेसर रामकुमार शर्मा महोदयाः ते जयपुर परिसरस्य सेवानिवृत्ताः आचार्याः। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य च भूतपूर्वाः साहित्य विभाग अध्यक्षाः अधिष्ठातारश्च आसन्। एवमेव कविरस्मि श्री ब्रजकिशोर त्रिपाठी महोदयाः ओडिशा राज्ये लब्धावसाद संस्कृत शिक्षकाः। तेपि अस्माभिः सह आवासीय पटले संयुक्ताः सन्ति। डॉक्टर मिश्र महोदयाः सहाचार्याः हरियाणा संस्कृत विद्यापीठे बघोलास्थे। प्रोफेसर विश्व महोदयाः वरिष्ठाः आचार्याः वेद वेदांग वैदिक विज्ञानस्य ते अधिष्ठातारः। केन्द्रीय संस्कृत विश्वविद्यालयस्य गंगास्थे ते अधुना वरिष्ठाचार्यत्वेन कार्यं सम्पादयन्तः सन्ति। डॉक्टर शशिकांत तिवारी महोदयाः ससदर इत्युपाख्याः राजकीय संस्कृत महाविद्यालये बिहारस्य पटनास्थे सहायक प्राचार्य पदे अधुना कार्यं सम्पादयन्तः सन्ति। प्रोफेसर सतीश कुमार कपूर महोदयाः साहित्य विद्या शाखा संयोजकाः केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रणवीर परिसरस्य तथा च तस्यैव परिसरस्य सहनिदेशकाः। एवमेव भवन्तः सर्वे अत्र समुपस्थिताः कविवर्याः काव्यरसिकाः केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रकाशन विभागस्य मान्याः निदेशकाः आचार्याः काशीनाथ न्यौपाने महोदयाः केन्द्रीय संस्कृत विश्वविद्यालयस्य पुस्तकालय अध्यक्षाः डॉक्टर पुरन्मल गुप्त महोदयाः एवं समेपि भवन्तः भवत्यश्च विद्वांसः विदुष्यः समेषां भवताम् एकतन्त्रेण स्वागतं व्याहृत्य तत्र काव्यपाठं प्रवर्तयितुम् अध्यक्ष महोदयानाम् अनुमतिं काङ्क्षे। अनुक्रमम् अस्माकं विश्रुत कवयः वरिष्ठाः आचार्याः श्रेष्ठाः विद्वांसः यैः अयं मुख्यालय परिसरोपि स्वीयैः भव्यैः समुपस्थिति भव्यया समुपस्थित्या संशोभितः अनेके च परिसराः निदेशकत्वेन आचार्यत्वेन च समभ्यर्थिताः। तानम् अभ्यर्थये यत् स्वीयेन काव्यालापेन अस्मान् तोषयन्तु इति। आचार्यान् प्रोफेसर बनमाली विश्वाल महोदयान् ये खलु प्रयागराजतः अस्माभिः सह अधुना संयुक्ताः वर्तन्ते। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः।
पार्वती परमेश्वर केंद्रीय संस्कृत विश्वविद्यालयस्य अस्मिन् कविसपर्या कार्यक्रमे तत्र भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनम्। सर्वेभ्यः संस्कृत सप्ताहस्य नैकाः शुभकामनाः। कार्यक्रमस्य अस्य अध्यक्षाः शैक्षिकाधिष्ठातारः आचार्याः झा महोदयाः, केन्द्रीय संस्कृत विश्वविद्यालयस्य संरक्षकाश्च सम्मान्याः कुलपतयः आचार्याः श्रीनिवास बरखेडी महोदयाः, कविसपर्यायां समुपस्थिताः समेपि कवयः प्रोफेसर रामकुमार शर्मा महोदयाः, डॉक्टर निरंजन मिश्र महोदयाः, प्रोफेसर सतीश कुमार कपूर महोदयाः, श्री भद्रकिशोर त्रिपाठी महोदयाः, डॉक्टर राजकुमार मिश्र महोदयाः, डॉक्टर उदित नारायण पांडेय महोदयाः, डॉक्टर शशिकांत तिवारी महोदयाः, संचालकाश्च कवयः प्रोफेसर सुज्ञान कुमार महांती महोदयाः तथा मुख्यालयस्य समेपि निदेशकः कविसपर्यायाः कृते प्रदत्तं विकसितं भारतम् अवलोक्य शीर्षकं विकसितं हि भारतम्। विकसितं यदा भवेत् निरंतर विकासेन निवेदयामि एकवारं वियुक्ता भूत्वा पुनः संयुक्ता भवन्तु। मन्ये तत्र भवतां शब्देषु प्रतिबन्ध अंतरायः जायते, अतः एकवारं निवृत्य पुनः संयुक्ता भवन्तु इति निवेदयामि। मन्ये केवलम् ऑडियो द्वारा अपि भवन्तः कदाचित् तत्र स्वर श्रुतौ अंतरायः अनुभूयते इति निवेदनं। क्षम्यताम्। इदानीं श्रूयते? आचार्य श्रूयते? श्रूयते वा? ओम स्पष्टम्। सर्वविधैश्च विकसितं हि भारतम्। राष्ट्रं विकासशीलं च विकसितं यदा भवेत् निरंतर विकासेन राष्ट्रं विकसितं मतम्। न केवलं कल्पनास्ति विकसितं हि भारतं, राष्ट्रस्य दृढसंकल्प परिणामो न संशयः। कश्चन दृष्टिकोणोऽत्र सर्वकारस्य वर्तते, स्तंभेषु च चतुर्ष्वेव स च दृष्टिकोणः स्थितः। कृषकास्तु दरिद्रा वा कृषकाः स्युः दरिद्रा वा युवानो महिला अथवा एकैकस्य राष्ट्रं विकसितं भवेत्। प्रगतिश्च राष्ट्रे चैव सुशासनम् आर्थिकश्चेत् विकासः स्यात् पर्यावरण संपदा। अर्थव्यवस्थया यत्र तकनीकी भवेत् दृढा, जीवनस्य स्तरो यत्र सामग्र्येणोन्नतो भवेत्। उच्चशिक्षा व्यवस्था पराश्रयं विना यदा श्रेष्ठ संसाधनैर्युक्तं राष्ट्रं विकसितं मतम्। स्वोत्पाद वस्तुजातेन जनाश्चेत् जीवितुं क्षमाः, तदा विकसितं तच्च राष्ट्रं भवितुम् अर्हति। स्वस्ववृत्तिबलेनैव प्रजाश्चेत् स्वावलम्बिनः, सर्वकार्य साहाय्यं विना विकसिता स्वयं। समृद्धं भारतं लोके युग युगान्तरात् पुनः संस्कृतिर्न समृद्धा अस्ति, संस्कृतिर्न समृद्धा अस्ति, समृद्धा चास्ति स्मृता। आसीत् विश्वगुरुरेव पुरा काले च भारतम्, आध्यात्मिकश्च देशो नः वैज्ञानिकोऽपि सर्वथा। पुरा तु गणितं विश्वं
शिखितवच्च भारतं विश्वाय शून्य सिद्धान्तः प्रदत्तो भारतेन वै। समृद्धास्ति पुरा कालात् आयुर्विद्या च भारते आसीत् शल्य चिकित्सायां दक्षता सुश्रुतस्य वै। समृद्धं शास्त्रशस्त्राभ्यां समृद्धं शस्त्रशास्त्राभ्यां विद्याश्रेष्ठैश्च भारतं ज्योतिष वास्तुशास्त्राभ्यां योगेन दर्शनैः समे। एवं आधुनिके काले विज्ञानं भाति भारते प्रौद्योगिक्यां च विद्यायां भारतं भाति साम्प्रतं। भूतले चान्तरिक्षेऽपि महदन्वेषणं कृतं मानवोड्डयनं चैवम् अन्तरिक्षेऽपि दृश्यते। अंतरिक्ष प्रयाणे च साफल्यं भारतस्य वै सद्यः शुभांशु शुक्लेन पूर्वं राकेश शर्मणा। अस्माकं युद्ध सामर्थ्यं दृष्टं विश्वेन साम्प्रतं प्रतिभा वायुसेनाभिः विशिष्याद्य प्रदर्शिता। एवं हि तकनीक्यां च समृद्धं समाधृत्य अद्याङ्कीयं च भारतम् अंकीयं भारतं डिजिटल इंडिया। नवीना योजनाश्चाद्य प्रकल्पाश्च विनूतनाः क्वचित् भारत निर्माणं स्वच्छ भारत योजना एवमन्याः योजनाश्च नूतनाः प्रत्नाश्च भारते राष्ट्रं न प्रगतेर्मार्गे नेतुं संकल्पितः। यदा विविध सौविध्यैः भारतीयाश्च संयुताः राष्ट्रे विकसिते जाते नवः स्वप्नस्तु। यदा स्वास्थ्येन संयुक्तं जातशिक्षया युक्तं राष्ट्रं विकसितं मतं। यत्र जीवन्ति बालास्तु कुपोषणं विना समे बालाश्च शिक्षिताः सर्वे राष्ट्रं विकसितं तदा। युवानो यदि राष्ट्रस्य भवेयुरुच्चशिक्षिताः योग्यतानुगुणं वृत्तिं लब्ध्वा तुष्टाश्च सर्वथा। कृषकाश्चित् कृषिं कृत्वा लभन्ते फलमुत्तमं श्रमिकाः श्रमदानस्य भवन्ति फलभागिनः। केवलं ध्येयवाक्यं न विकसितं हि भारतं एतदुत्तरदायित्वं भारतवासिनां पुनः। नैराश्यं न प्रसंगेऽस्मिन् सन्तोषः प्रगतो महान् सर्वेद्य स्वस्वदायित्वं निर्वहन्ति निजेच्छया। निजशक्तिभिरुत्थाय चाग्रे सरति भारतं ज्ञान प्रकाशते नवः। ज्ञान विज्ञानयोः क्षेत्रे प्रकाशः सृज्यते नवः। युग संप्रेरकाः बालाः नवशिक्षण संयुताः महिलानां प्रवेशोद्य सर्वक्षेत्रेषु दृश्यते। आर्थिक स्थितिरद्यास्ति भारतस्य समुन्नता। कृषकाः सस्य संभारैः कृषकाः संपन्नाः सन्ति भारते। हीनभावात् विमुक्ताश्च स्वच्छकाराः साम्प्रतम् अद्य समार्जनीं धृत्वा मार्गेऽधिकारिणः। न कोऽपि दलितश्चाद्य श्रमिकः गौरवान्वितः न च कर्मकरास्तेद्य कथ्यन्ते कर्मयोगिनः। ज्ञान परंपरास्माकं विश्वं विस्मापयत्यहो। ज्ञान परंपरास्माकं विश्वं विस्मापयत्यहो। अद्यापि विविधा विद्याः हस्तलेखे सुरक्षिताः। कार्याणि श्रमसाध्यानि वयं श्रमस्य वयं समर्चकाः। ते सत्यमप्यत्र विज्ञानं क्वचित् कृषिः क्वचित् सेना विजयतेद्य भारत। विस्मृत्य भेदभावांश्च न द्वेषवृत्तयो जनाः मैत्रीभावश्च राष्ट्रेद्य सर्वे राष्ट्रस्य सेवकाः। प्रगतेर्लक्ष्यमस्माकं सीमाकाशश्च वर्तते विविधां प्रगतिं प्राप्तुम् अहर्निशं यतामहे। वयं सर्वे प्रयत्नेन शाश्वतं लक्ष्यमाप्नुमः। विश्वमञ्चे सगर्वं वै दीपयामश्च भारत। यदि नागरिकाः सर्वे जागरूकास्ते विकसितं च तन्मतं
सर्वविधविकासैश्च विकसितं हि भारतम्। अन्ते च एकेन पद्येन भारतवन्दनं कृत्वा विरम्यते। जत्राम्भोधिजलं स्वराष्ट्रमहिमा ख्याने तरंगायितम्। जत्राम्भोधिजलं स्वराष्ट्रमहिमा ख्याने तरंगायितम्। देवांस्तोषयितुं समर्चन विधौ चित्तं च लालायितम्। क्षेत्रं जत्र सदा जनान् नदयितुं धान्यैः सुवर्णायितम्। वन्दे तं जगतां हिते प्रमुदितं वन्दे प्रियं भारतम्। गंगा जत्र मता त्रिलोकसरिता मातेव त्रातुं जनान् नद्यः ख्यालयितुं वहन्ति सततं देवाङ्घ्रियुगान् पुनः। देवाय मुदिताः भक्तेभ्यः शुद्धाशिषः वन्दे तं जगतां हिते प्रमुदितं वन्दे प्रियं भारतम्। दीर्घा कविता वर्तते परन्तु पद्यद्वयं श्रावयित्वा विरम्यते। सर्वान् धन्यवादान् प्रदाय प्रणम्य च विरम्यते मया। आचार्याणां कविवर्याणां वनमालि विश्वाल महोदयानां काव्येषु सकलस्य विश्वजनीन वृत्तान्तस्य वैश्विकं चित्रणं दृश्यते। वनमालिन् यशस्शालिन् वनमालिन् यशस्शालिन् सुकाव्यालिन् कृतिस्तव। वनमालिन् यशस्शालिन् सुकाव्यालिन् कृतिस्तव। प्रिया प्रियाङ्कपालीव प्रिया प्रियाङ्कपालीव नावर्जयति कं नरम्। तव काव्यं जगद्ग्राह्यं तव काव्यं जगद्ग्राह्यं सहृदय हृदः प्रियं रसालं सहजास्वाद्यं रसालं सहजास्वाद्यं कस्य नो हरते मनः। रसालं सहजास्वाद्यं कस्य नो हरते मनः। एवं